जय श्रीमन्नारायण। उत्तर अमेरिकायाम् अर्कन्सा नगरे बेण्टन्विल् क्षेत्रे स्थित श्रीरामानुजदास श्रीमन् वेणुगोपालमहोदयः भगवद्गीतायाः भाष्यं दत्तवान्। इदानीं तस्य भाष्यं संस्कृतभाषायां शृण्वन्तु। अष्टमोऽध्यायः अक्षरब्रह्मयोगः, तृतीयः श्लोकः। अक्षरं ब्रह्म परमं स्वभावः अध्यात्मम् उच्यते। भूतभाव उद्भवकरः विसर्गः कर्मसंज्ञितः। ओम। गीताचार्यः श्रीकृष्ण परमात्मा अर्जुन समेतम् अस्मान् सर्वान् अक्षरब्रह्मयोगं शिक्षयति। परमात्मा वदति, अर्जुन, किं तद् ब्रह्म इति पृष्टवान् किल? शुद्धम् अक्षरं च आत्मस्वरूपं यत् प्रकृतेः भिन्नं तथा अद्वितीयम् अपूर्वं च भवति तत् ब्रह्म इति उच्यते। अर्जुन, तव द्वितीयः प्रश्नः, अध्यात्मा किं भवति इति। अध्यात्मा इत्युक्ते सूक्ष्मशरीरं यत् आत्मानम् अवलम्बते तथा एकशरीरात् अन्यशरीरं तत् शरीरवासनासहितं प्रविशति। शरीरवासनासहितं सूक्ष्मशरीरं यत् आत्मानम् अवलम्बते तदेव अध्यात्मा भवति। अर्जुन, इदानीं तव तृतीयः प्रश्नः, किं कर्म इति। भूतभावानाम् उद्भवकरः विसर्गः कर्म इति उच्यते। इदानीम् एतेषां विषये, ब्रह्मणः विषये, अध्यात्मनः तथा कर्मणः विषये कैः ज्ञातव्यं भवति? ये भक्ताः मम शरणं प्राप्य आत्मदर्शनम् आत्मसाक्षात्कारं वा प्राप्तुम् इच्छन्ति तैः ज्ञातव्यं भवति। अर्जुन, यदा ते अक्षरं शुद्धं च आत्मनः विषये अवगच्छन्ति ते मां प्राप्तुं काङ्क्षन्ते। तदर्थं ब्रह्मणः ज्ञानं भवेत्। द्वितीयः अध्यात्मा, यत् सूक्ष्मशरीररूपं यत् वर्तमानकर्मवासनायुक्तं नूतनशरीरं प्रविशति। यदा जीवभूताः अध्यात्मनः विषये अवगच्छन्ति तथा अध्यात्मनः कारणेन ते पुनः पुनः जननमरणचक्रे बद्धाः भविष्यन्ति तथा शुद्ध आत्मरूपं स्वीकृत्य कदापि मां प्राप्तुं न शक्नुवन्ति इति च अवगच्छन्ति तर्हि ते कर्मवासनायुक्तं सूक्ष्मशरीरात् मुक्तो भवितुं प्रयत्नं कुर्वन्ति। तदर्थम् अध्यात्मनः ज्ञानम् अपि आवश्यकं भवति। अखिलकर्मणः ज्ञानं किमर्थम्? अखिलकर्म भूतभावानाम् उद्भवकरः विसर्गः भवति। अस्य सम्प्रभावात् ते जननमरणचक्रे एव परिभ्रमन्ति। तदर्थम् अखिलकर्मणः ज्ञानं भवति चेत् ते लौकिकसम्भोगात् मुक्तिं प्राप्तुं प्रयत्नं कुर्वन्ति। एवम् आत्मदर्शनम् आत्मसाक्षात्कारं वा प्राप्तुम् अक्षरम् अपूर्वं तथा शुद्धब्रह्मणः ज्ञानम् आवश्यकम्। तथा शुद्धब्रह्मं प्राप्तुं बाधकाः रोधकाः भवन्ति इति कारणात् अध्यात्मनः अखिलकर्मणः च ज्ञानम् आवश्यकम्। श्रीकृष्णपरमात्मानं प्राप्तुं
तथा आत्मदर्शनम् आत्मसाक्षात्कारं वा प्राप्तुम् इच्छन्तः जीवभूतेभ्यः किं किं ज्ञातव्यम् इति श्रीकृष्णपरमात्मा अत्र स्पष्टतया वर्णयति। श्रीकृष्णपरमात्मनः उपदेशान् ध्यायन्तः कथं शुद्धात्मानः वयम् अस्मिन् जगति लौकिकभोगवशाः भूत्वा जननमरणचक्रे बद्धाः स्मः इति अवगच्छन्तः ततः विमुक्ताः भूत्वा स्वसत्य आत्मस्वरूपं प्राप्तुं परमात्मनः शरणं प्राप्तुं च प्रयत्नं कुर्वन्तः श्रीकृष्णपरमात्मनः वचनानि अनुसरामः। अक्षरं ब्रह्म परमं स्वभावोऽध्यात्ममुच्यते भूतभावोद्भवकरो विसर्गः कर्मसंज्ञितः। श्रीमद्भगवद्गीतायाः सारांशः अष्टप्रतिज्ञाः च। श्रीकृष्णपरमात्मना भगवद्गीतायाः 18 अध्याये 65 श्लोकात् 70 श्लोकेषु 8 विषयाः गीतायाः सारांशरूपेण उक्ताः सन्ति। श्रीकृष्णः वदति, एतेषाम् 8 विषयाणाम् अनुसारिणः एव मम प्रियाः, अहं तान् सर्वथा रक्षिष्यामि इति। श्रीकृष्णपरमात्मनः सम्पूर्णां भगवद्गीतां श्रुत्वा अर्जुनः वदति यत् करिष्ये वचनं तव इत्युक्ते, हे कृष्ण, भवान् यथा वदति तथैव करिष्यामि। अत एव श्रीकृष्णः सर्वविधसाफल्येन जयेन च अर्जुनम् अनुगृहीतवान् अस्ति। वयमपि एतान् 8 विषयान् अनुसरेम इति प्रतिज्ञां कुर्मः। अस्य वचनस्य अपेक्षया अन्य पूजा, तपः, यज्ञः किमपि नास्ति एव। एताः 8 प्रतिज्ञाः स्वमनसि हृदये च धारयन्तु। एतया प्रतिज्ञया श्रीकृष्णस्य प्रीतं मुखं वयं पश्येम। इदानीम् अस्माकम् 8 प्रतिज्ञाः। भो श्रीमन्नारायण, यथा सूचितं भवता अहं सदा भवन्तं ध्यायामि। भो श्रीमन्नारायण, यथा उपदिष्टं भवता अहं सदा भक्तो भवामि। भो श्रीमन्नारायण, भवान् यावत् तृप्तिः भवेत् तावत् भवन्तं सेविष्ये। भो श्रीमन्नारायण, मम महती विश्वासः यत् अहं भवतः भक्तोऽस्मि। बद्धाञ्जलि भूत्वा भवन्तं सदा वन्दे। भो श्रीमन्नारायण, अहं भवतः वचनानि स्मरामि। मामेकं शरणं व्रज। भो श्रीमन्नारायण, भवतः चरणे एव आगतोऽस्मि। भो श्रीमन्नारायण, पुनः स्मरामि भवतः वचनं, मा शुच। अहं कदापि न दुःखो भवामि। भो श्रीमन्नारायण, श्रीमद्भगवद्गीताम् अस्मभ्यं दत्त्वा अस्मान् सर्वान् अनुगृहीतवान् अस्ति। प्रतिदिनं भगवद्गीतायाः एकं श्लोकं वा शृणोमि उत वदामि इति प्रतिज्ञां करिष्ये। भो श्रीमन्नारायण, सर्वेभ्यः मानवेभ्यः भगवद्गीता भवता अनुगृहीता अस्ति। अज्ञातेभ्यः जनेभ्यः अपि एतां भगवद्गीतां नेतुं यतिष्ये। भो श्रीमन्नारायण, यथा भवता उक्तं तथा करिष्ये। यथा भवतः इच्छा तथैव आचरणं करिष्ये। भवतः एव सेवां करिष्ये। यदि एवं श्रीमन्नारायणस्य वचनं पालयेम तर्हि तदेव प्रत्येकस्य पूजा भविष्यति। पूर्णविश्वासेन पुनः प्रतिज्ञां कुर्मः। भो श्रीमन्नारायण, करिष्ये वचनं तव। अक्षरं ब्रह्म परमं स्वभावः अध्यात्मम् उच्यते भूतभाव
उद्भवकरः विसर्गः कर्मसंज्ञितः ॐ अक्षरं ब्रह्म परमं स्वभावोऽध्यात्ममुच्यते भूतभावोद्भवकरो विसर्गः कर्मसंज्ञितः